ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। नूतनजलधररुचये गोपवधूगीतकुलचौराय तस्मै कृष्णाय नमः। संसारमहीनभस्य बीजाय चूडामणिकृतविधुर्बलयीकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। अनेकाश्रय पर्याप्ता एते तु परिकीर्तिताः अपेक्षा बुद्धिनाशाच्च नाशस्तेषां निरूपितः। तर्हि द्वित्वादिसङ्ख्यानां विषये इदमुच्यते। पूर्वमुक्तं द्वित्वादयः परार्धान्ता अपेक्षा बुद्धिजामताः इति। अपेक्षा बुद्ध्या एतेषाम् उत्पत्तिर्भवति। एवम् अनेकाश्रय पर्याप्ताः अनेकत्र द्वित्वादयः एकस्मिन्नेव समये वर्तन्ते इति अभिप्रायः। तत्र द्वेधा सम्बन्धः द्वित्वादिसङ्ख्यानां भवति। एकं भवति पर्याप्तिः, अपरं भवति समवायः। इदमपि प्रायः प्रागुक्तमेव अस्ति। यद्यपि द्वित्वादिसमवायः प्रत्येकं घटादावपि वर्तते, तथापि एको द्वौ इति प्रत्ययाभावात् एको न द्वौ इति प्रत्ययसम्भवाच्च द्वित्वादीनां पर्याप्तिलक्षणः कश्चन सम्बन्धः अनेकाश्रयः अभ्युपगम्यते। इदम् एकः द्वौ इति कदापि नास्ति। एकः द्वौ इति प्रत्ययः नैव सम्भवति, परम् एकः न द्वौ इति प्रत्ययस्तु अस्ति। अतः तत्र द्वित्वादेः तत्र सम्बन्धः समवायसम्बन्धोऽप्यस्ति। तथापि यदि समवायसम्बन्धः अस्ति इत्युच्यते तर्हि प्रत्येकमपि द्वित्वमस्ति। घटपटयोः यत् द्वित्वमस्ति तत् समवायसम्बन्धेन घटेऽप्यस्ति पटेऽप्यस्ति चेत् घटः द्वौ इति प्रत्ययः स्यात्। अतः तद्वारणार्थं किं क्रियते? पर्याप्तिः इति कश्चन सम्बन्धः तत्र अङ्गीक्रियते। अनेकाश्रयः अयं सम्बन्धः। तर्हि द्वित्वं पर्याप्तिसम्बन्धेन घटेन पटेन उभाभ्यामपि सम्बध्यते इति तत्र अङ्गीक्रियते। तदेव अनेकाश्रयः। अनेकाश्रय पर्याप्ता पर्याप्ता पर्याप्तिसम्बन्धेन यद्वर्तते तत्पर्याप्तं भवति। तर्हि द्वित्वं पर्याप्तम्। अनन्तरम् अपेक्षा बुद्धिजा मताः इत्युक्तं। नाम अपेक्षा बुद्ध्या द्वित्वादिसङ्ख्यानाम् उत्पत्तिर्भवति इति युक्तं। तत् कथम् इति चेत् अत्र क्षणप्रक्रिया पुनः उच्यते। प्रथमम् अपेक्षा बुद्धि नाम प्रथमक्षणे अपेक्षा बुद्धिः, द्वितीयक्षणे द्वित्वस्य उत्पत्तिः। किन्तु द्वित्वम् उत्पन्नं चेत् सम्भव नाम तावता अलम् वा इत्युक्तौ न, किन्तु इमौ द्वौ घटौ इति पर्यन्तं वक्तव्यम्। तर्हि तत्र द्वित्वस्य सविकल्पकं ज्ञानम् अपेक्षते, तदानीमेव इमौ द्वौ घटौ इति प्रत्ययः सम्भवति। तर्हि तावत्पर्यन्तम् आदौ तत्र प्रक्रिया ज्ञातव्या। एवमेव पूर्वं निर्विकल्पकज्ञानं सविकल्पकज्ञानम् इति यदा आगतं तदापि उक्तमासीत् यत् निर्विकल्पकज्ञानस्य कुत्र उपयोगः इत्युक्तौ सविकल्पकज्ञाने उपयोगः। विशिष्टबुद्धौ विशेषणज्ञानं कारणम् इति रीत्या निर्विकल्पकज्ञाने यः विषयः तस्य सविकल्पकज्ञाने यः विषयः तस्य निर्विकल्पकं ज्ञानं प्राक् अपेक्षते इति पूर्वमुक्तं। तदत्र इदानीम् उपयुज्यते। तर्हि प्रथमक्षणे अपेक्षाबुद्धिः कथं भवति इत्यग्रे उच्यते। तथापि अयमेकः इति गणना यत्र क्रियते सा बुद्धिः अपेक्षाबुद्धिः इति स्वीक्रियते। तर्हि प्रथमम् अपेक्षाबुद्धिः, ततः द्वित्वोत्पत्तिः, द्वित्वसङ्ख्यायाः उत्पत्तिः, ततः विशेषणज्ञानं। किं रूपं विशेषणं? विशेषणं नाम किं? द्वित्वे विशेषणं किं? द्वित्वमेति संख्या। तर्हि द्वित्वे विशेषणं द्वित्वत्वम्। तर्हि द्वित्वत्वस्य निर्विकल्पकं ज्ञानं तद् विशेषणज्ञानं। तर्हि तृतीयक्षणे किं जातं? द्वित्वत्व निर्विकल्पकम्। तदुत्तरं द्वित्वत्व विशिष्ट प्रत्यक्षम् अपेक्षा बुद्धिनाशश्च। चतुर्थक्षणे किमस्ति? द्वित्वत्व सविकल्पकं ज्ञानं जातम्। एवम् अपेक्षा बुद्धिः या प्रथमक्षणे उत्पन्ना सा चतुर्थक्षणे नष्टा। ततः पुनः न पुनः एकवारं तत् द्वित्वत्वमिति निर्विकल्पकं ज्ञानं जातम्। एवं द्वित्वत्व निर्विकल्पक ज्ञानं यज्जातम् इदं विशेषणज्ञानं। द्वित्वत्वं यदि विशेषणं तर्हि तेन विशिष्टं किं भवति? द्वित्वम्। द्वित्वत्व द्वित्वं विशिष्टं किं? द्वित्वम्। द्वित्वम् तर्हि एवं। द्वित्वस्य
विशिष्टज्ञानं नाम सविकल्पकज्ञानं जायते चतुर्थक्षणे यस्मिन् तदुत्तरमेव इमौ द्वौ इति प्रत्ययः भवति नाम तदादृत्यैव तृतीयक्षणे द्वित्वत्व निर्विकल्पकज्ञानं जातं, चतुर्थक्षणे चतुर्थक्षणे द्वित्वत्व सविकल्पकम्। एवं द्वित्वत्व हा। सविकल्पकम् अथवा द्वित्व सविकल्प नाम द्वित्वत्व विशिष्ट ज्ञानं तदेव द्वित्व सविकल्पकम् इत्यपि वक्तुं शक्यते। हम्म। परहे तत्र सविकल्पकज्ञाने कः किं विशेष्यं द्वित्वं विशेष्यं द्वित्वत्वं प्रकारः सम्बन्धः अपि तत्र संसर्गः अस्ति तयोर्मध्ये स्वरूपसम्बन्धः इति संसर्गोऽपि तत्र भवति अथवा तत्र इदं समवायः इत्येव द्वित्वत्वम् इति जातिः इति स्वीकृत्यापि वक्तुं शक्यते। तर्हि हम्म। अत्र चतुर्थक्षणे तस्मिन्नेव क्षणे अपेक्षा बुद्धिर्नश्यति इदमपि अस्ति। यदा अपेक्षा बुद्धिया द्वित्वमुत्पन्नं खलु तर्हि अपेक्षा बुद्धि कारणं नष्टं चेत् द्वित्वरूपकार्यमपि नश्यति। तर्हि पञ्चमक्षणे द्वित्वरूपसङ्ख्यायाः नाशः द्वित्वसङ्ख्यायाः नाशः ततः द्वित्वनाशः। तर्हि पुनः प्रथमक्षणे प्रथमम् अपेक्षाबुद्धिः नाम प्रथमक्षणे अपेक्षाबुद्धिः अयमेकः इति, द्वितीयक्षणे द्वित्वोत्पत्तिः, तृतीयक्षणे द्वित्वत्व निर्विकल्पकात्मकं विशेषणज्ञानं, चतुर्थक्षणे द्वित्वत्व विशिष्ट प्रत्यक्षं नाम द्वित्व सविकल्पक ज्ञानम् अपेक्षाबुद्धिनाशश्च, पंचमक्षणे द्वित्वस्य नाशः इति क्षणप्रक्रिया। तर्हि अत्र आशंका भवति तर्हि इदानीं क्षणप्रक्रियायाम् अपेक्षाबुद्धिः प्रथमक्षणे उत्पन्ना चतुर्थक्षणे नष्टा तर्हि त्रिक्षणपर्यन्तम् अपेक्षाबुद्धिरस्ति। बुद्धिर्नाम किं ज्ञानमेव खलु। तर्हि पूर्वं योग्यविभुविशेषगुणानां स्वोत्तरवृत्तिविशेषगुणनाश्यत्वम् इति नियमः इति उक्त्वा योग्यविभुविशेषगुणानां क्षणिकत्वम् उक्तं। क्षणिकत्वं नाम किम् इत्युक्तौ द्विक्षणावस्थायित्वम् इत्युक्तं खलु। तर्हि तादृशनियमस्य इदानीं भङ्गः स्यात् खलु इति आशंका भवति। तस्य अतः उच्यते यद्यपि ज्ञानानां द्विक्षणमात्रस्थायित्वं योग्यविभुशेषगुणानां स्वोत्तरवर्तिगुणनाश्यत्वात् तथापि अपेक्षाबुद्धेः त्रिक्षणावस्थायित्वं कल्प्यते। किन्तु अपेक्षाबुद्धेरेव अयं विशेषः यत् अपेक्षाबुद्धिः क्षणत्रयं तिष्ठति। किमर्थमेवम् अङ्गीकर्तव्यं? तृतीयक्षणे एव तस्य नाशः कुतो न, चतुर्थक्षणे किमर्थं नाशः अङ्गीकर्तव्यः इति चेत् यदि इदानीं पूर्वोक्तप्रक्रियायां यदि प्रथमक्षणे अपेक्षाबुद्धिः, द्वितीयक्षणे द्वित्वस्योत्पत्तिः, तृतीयक्षणे अपेक्षाबुद्धिर्नष्टश्चेत् तृतीयक्षणे किं भवति? सविकल्पकं भवति। सविकल्पकं यदा नश्यति तदुत्तरं क्षम्यतां निर्विकल्पकज्ञानं भवति। द्वित्वत्व निर्विकल्पकज्ञानं भवति तृतीयक्षणे। तर्हि तदुत्तरक्षणे सविकल्पकं प्रत्यक्षम् अपेक्षते। तर्हि प्रत्यक्षं प्रति विषयस्य कारणत्वं विद्यमानस्य विषयस्य कारणत्वं तत्र अङ्गीकर्तव्यं। यदि घटः न स्यात् तर्हि चक्षुरिन्द्रियेण सम्बन्धः न सम्भवति चेत् तर्हि प्रत्यक्षं न भवति। तर्हि प्रत्यक्षे विषयस्य नाम प्रत्यक्षोत्पत्तिक्षणे विषयस्य सत्ता अपेक्षते। यदि तृतीयक्षणे एव अपेक्षाबुद्धिर्नश्यति तर्हि कारणनाशात् द्वित्वरूपविषयस्य कार्यस्य नाशे द्वित्वरूपविषयस्य अभावात् चतुर्थक्षणे तत्र द्वित्वस्य सविकल्पकं ज्ञानं न स्यात् इति उच्यते। यद्यपि ज्ञानानां द्विक्षणमात्र स्थायित्वं योग्यविशेषगुणानां स्वोत्तरवर्तिगुणनाश्यत्वात् तथापि अपेक्षाबुद्धेः त्रिक्षणावस्थायित्वं कल्प्यते। किमर्थम्? अन्यथा यदि त्रिक्षणावस्थायित्वम् अपेक्षाबुद्धेः न स्यात् तर्हि निर्विकल्पककाले नाम तृतीयक्षणे अपेक्षाबुद्धिनाशात् नाशानन्तरं द्वित्वस्यैव नाशः। तृतीयक्षणे अपेक्षाबुद्धिर्नष्टश्चेत् चतुर्थक्षणे द्वित्वमेव नश्यति। तर्हि द्वित्वस्यैव नाशः स्यात् न तु द्वित्वप्रत्यक्षं भवति। तदानीं द्वित्वप्रत्यक्षं न सम्भवति यदि तत्र द्वित्वमेव न स्यात्। किमर्थं? विषयाभावात्। विद्यमानस्यैव चक्षुरादिना ज्ञानजननोपगमात् विद्यमानस्य विषयस्य एव इन्द्रियेण ग्रहणं सम्भवति इति उच्यते। तर्हि विषयः एव यदि न स्यात् द्वित्वरूपः तर्हि कुतः तस्य प्रत्यक्षं सम्भवति? अतः चतुर्थक्षणे यदि तत्र किं तृतीयक्षणपर्यन्तं यद्यपेक्षाबुद्धिर्न स्यात् तर्हि चतुर्थक्षणपर्यन्तं द्वित्वरूपविषयः न स्यात्। यदि चतुर्थक्षणे द्वित्वरूपविषयः न स्यात् तर्हि द्वित्वस्य प्रत्यक्षं न स्यात्। अतः एतदन्यथानुपत्य अपेक्षाबुद्धिमात्रस्य योग्यविभुविशेषगुणेषु अपेक्षाबुद्धिमात्रस्य
त्रिक्षणावस्थायित्वं कल्प्यते अन्येषां गुणानां तावत् योग्यविशेषगुणानां द्विक्षणावस्थायित्वमेव अपेक्षाबुद्ध्यतिरिक्तबुद्धेरपि द्विक्षणावस्थायित्वमेव इति नियमः विद्यमानस्यैव चक्षुरादिना ज्ञानजननोपगमात् तस्मात् द्वित्वप्रत्यक्षादिकम् अपेक्षाबुद्धेः नाशकं कल्प्यते तर्हि द्वित्वप्रत्यक्षमेव अपेक्षाबुद्धेः नाशकं भवति तेन पञ्चमक्षणे द्वित्वस्य नाशः इति एवं रूपेण कल्प्यते न च तर्हि अत्र इदं भवति खलु अपेक्षाबुद्धिः केन योग्यविभुविशेषगुणेन नश्यति इत्युक्तौ प्रत्यक्षचतुर्थक्षणे यत् द्वित्वप्रत्यक्षमुत्पन्नं तत्र प्रत्यक्षात्मकेन योग्यविभुविशेषगुणेन स्वोत्तरवर्तिना तत्र अपेक्षाबुद्धेः नाशः भवति यथा प्रथमज्ञानेन द्वितीयज्ञानस्य नाशः तद्वत् द्वितीयज्ञानेन क्षम्यतां द्वितीयज्ञानेन प्रथमज्ञानस्य नाशः तद्वत् प्रकृते द्वित्व सविकल्पकज्ञानेन द्वित्वप्रत्यक्षेण अपेक्षाबुद्धेः नाशः कल्प्यते इति स्वीक्रियते न च अपेक्षाबुद्धिनाशात् कथं द्वित्वनाशः इति वाच्यम् अपेक्षाबुद्ध्या द्वित्वसङ्ख्यायाः उत्पत्तिर्भवतु किन्तु अपेक्षाबुद्धिनाशेन किमर्थं तस्य नाशः कल्पनीयम् तथा किमपि नापेक्षते खलु किमर्थम् इति चेत् कालान्तरे द्युत्तप्रत्यक्षाभावात् यद्यपेक्षा बुद्धिः तत्र नश्यति तर्हि तदुत्तरम् इदानीं पश्यन्तु बहुधा भवति खलु इदं किं यदा नोट् भवति खलु 50 रूपीस् अथवा 100 रूपीस् तद् यदा बण्डल् एकं भवति तर्हि तत्र यदा गणना आरभ्यते मध्ये कदाचित् विस्मर्यते चेत् पुनः गणना आरभ्यते खलु तर्हि किमर्थं तथा गणना एव बुद्धिरेव खलु अपेक्षा बुद्धिः मध्ये स्थगिता अथवा केनचित् अन्यया बुद्ध्या सा प्रतिबद्धा चेत् पुनः तत् सा संख्या का इति अस्माभिर्विस्मर्यते पुनः तत्र गणना आरभ्यते किमर्थम् अनेन ज्ञायते यत् अपेक्षाबुद्धिनाशेन संख्यायाः द्वित्वादिसंख्यायाः नाशः येन अपेक्षा बुद्ध्यात्मकेन कारणेन तद् जातं तन्नाशेन तस्यापि नाशः इति आनुभाविकमस्ति इत्यतः प्रकृते अपेक्षाबुद्धिनाशात् द्वित्वादिसंख्यायाः नाशः इत्यङ्गीकर्तव्यम् अपेक्षाबुद्धिः तदुत्पादिका तन्नाशात् तन्नाशः इति कल्पनात् इत्येवं रूपेण तत्र कार्यकारणभावः कल्प्यते अत एव तत्पुरुषीय अपेक्षाबुद्धिजन्यद्वित्वादिकं तेनैव गृह्यते इति कल्प्यते अनन्तरम् एवमपि अस्ति अपेक्षाबुद्धेः यम चैत्रस्य अपेक्षाबुद्ध्या चैत्रेणैव तत्र द्वित्वादिसंख्या तत्र ज्ञायते न तु मैत्रेण नाम एकः गणनां करोति अन्यः तत्र संख्यां जानाति इति न स्वयं यः गणनां करोति स एव संख्यां जानाति इदमपि अत्र ज्ञातव्यम् नाम संख्याज्ञानस्य अपेक्षाबुद्धेश्च सामानाधिकरण्यं कार्यकारणभावस्थले तदपि अस्ति न च अपेक्षाबुद्धेः द्वित्वप्रत्यक्षे कारणत्वम् अस्ति इति वाच्यं लाघवेन द्वित्वं प्रत्येव कारणत्वस्य उचितत्वात् नाम तर्हि तत्र आशंका किम् इत्युक्तौ अपेक्षाबुद्धेः द्वित्वादिप्रत्यक्षे कारणत्वमस्तु नाम द्वित्वप्रत्यक्षे कारणत्वमस्तु किमर्थं द्वित्व उत्पत्तौ तस्य कारणत्वं कल्प्यते इति आशंका नाम द्वित्वप्रत्यक्षं प्रति अपेक्षाबुद्धेः कारणत्वं भवतु किमर्थं द्वित्वरूपसंख्यां प्रति तस्य कारणत्वं कल्प्यते इति चेत् तत्र कार्यतावच्छेदकलाघवम् अनुरुध्य नाम अपेक्षाबुद्ध्या द्वित्वप्रत्यक्षं जायते चेत् इत्यङ्गीक्रियते नाम तं प्रत्येव तत् कारणम् इत्युच्यते तर्हि द्वित्वप्रत्यक्षत्वं तत्र कारणतावच्छेदकं स्यात् तदपेक्षया द्वित्वत्वं यत् कार्यतावच्छेदकं तत् लघुभूतं द्वित्वप्रत्यक्षत्वापेक्षया द्वित्वत्वं लघुभूतं तर्हि शरीरकृतं लाघवम् अनुरुध्य लाघवात् अपेक्षाबुद्धिः द्वित्वसंख्यां प्रत्येव कारणम् इति अंगीक्रियते प्रत्येव कारणत्वस्योचितत्वात् अतीन्द्रिये द्व्यणुकादावपेक्षा बुद्धिः योगिनां तर्हि इदानीं यत् परमाणुद्वयसंयोगात् द्व्यणुकत्रयसंयोगात् इत्येवम् उच्यते खलु तर्हि तत्र द्वित्वादीनां संख्यानाम् उत्पत्तौ कथम् अपेक्षाबुद्धेः कारणत्वं कल्पयितुं शक्यते यथा घटादिस्थले चेत् स्थूलवस्तुषु अयमेकः इति अस्माभिः इन्द्रियेण तस्य ज्ञानं तत्र सम्भवति किन्तु परमाणुस्थले वा द्व्यणुकस्थले वा
अपेक्षाबुद्धिरेव न सम्भवति इत्यतः यत् अत्यन्तं मुख्यं कारणं यत् कणादमते अथवा न्यायवैशेषिकयोः अभिन्नमेव तत् तत्र विरोधः तथा न अनुभूयते यत् परमाणुद्वयसंयोगात् द्वेणुकमुत्पद्यते द्वेणुकत्रयसंयोगात् एकं त्रिणुकमुत्पद्यते इत्यादिकं कल्प्यते तर्हि तत्र द्वित्वादिसङ्ख्या खलु अस्ति तर्हि द्वित्वादिसङ्ख्यां प्रति तत्र कस्य अपेक्षा बुद्धिः सम्भवति अस्माकं तु न सम्भवति इति चेत् तथा न योगिनां तत्र अपेक्षा बुद्धिः सम्भवति यतः योगज प्रत्यासक्तिः अस्माभिरङ्गीकृता तर्हि योगज प्रत्यासक्त्या योगिनां तत्र प्रत्यक् परमाणु द्व्यणुकादि विषयक अपेक्षा बुद्धिः सम्भवति अतः तत्र तेषां द्वित्वादि बुद्धिः सम्भवति अतः परमाणुद्वय संयोगात् तेष च अस्माकं प्रामाण्य बुद्धिरस्ति इत्यतः तैरुच्यते यत् परमाणुद्वय संयोगात् एकं द्व्यणुकं द्व्यणुकत्रय संयोगात् एकं त्रिणुकम् उत्पद्यते इति यद् तैः उपपाद्यते तदस्माभिरङ्गीक्रियते इति उच्यते सर्गादिकालीन परमाणुवादौ ईश्वर इदं भवतु इदं परमाणुद्वय संयोगे इति स्थितिकाले इदं सम्भवतु किन्तु अत्य परमा प्रथम सृष्टिस्थले तत्रापि परमाणुद्वय संयोगात् द्व्यणुकस्योत्पत्तिरिति वक्तव्यं खलु तदानीं तु योगिनः अपि न सन्ति योगिनः अपि संसारे एकदेशिनः एव तर्हि योगिनामप्युत्पत्तिः यदा न जाता तदा कथं वा परमाणुद्वय संयोगादित्यादिकम् उपादयितुं शक्यते इति चेत् तदुच्यते तदानीम् ईश्वरस्य अपेक्षा बुद्ध्या तत्र संख्यायाः उत्पत्तिः सर्गादिकालीन परमाणुवादौ ईश्वरीय अपेक्षा बुद्धिः ब्रह्माण्डान्तवर्ति योगिनाम् अपेक्षा बुद्धिर्वा तर्हि ईश्वरस्य वा भवतु ब्रह्माण्डान्तर्वर्ति योगिनां नाम अन्यस्मिन् ब्रह्माण्डे विद्यमानः नाम अस्माकम् इदानीं यदा उच्यते खलु मिल्की वेस् तत्र बहवः भवितुमर्हन्ति इत्येवं रूपेण अस्मिन् ब्रह्माण्डे यः कश्चित् योगी न स्यान्नाम किन्तु ब्रह्माण्डान्तरे नाम परस्मिन् ब्रह्माण्डे कश्चित् अन्यः योगी स्यात् तस्य अपेक्षा बुद्ध्या प्रकृते तत्र परमाणु अस्मिन् ब्रह्माण्डे परमाणुषु द्वित्वादीनाम् उत्पत्तिः इति वक्तुं शक्यते अतः ईश्वरस्य अपेक्षा बुद्ध्या वा ब्रह्माण्डान्तर्वर्ति योगिनाम् अपेक्षा बुद्ध्या वा द्वित्वादीनाम् उत्पत्तिर्भवति इति कृत्वा तत्र न कोऽपि क्लेशः इति तदुत्तरम् अपेक्षा बुद्धिः का कथं भवति इति चेत् अनेकैकत्वबुद्धिर्या सापेक्षा बुद्धिरिष्यते अयमेकः अयमेकः इत्याकारिका या बुद्धिः सा अपेक्षा बुद्धिः इत्यर्थः मल्टीवर्स् इत्येव वक्तुं शक्यते अयमेकः अयमेकः इत्याकारिका या बुद्धिः सा अपेक्षा बुद्धिः इति इदं तु बोध्यं यत्र अनियतैकत्वज्ञानं तत्र त्रित्वादिभिन्ना बहुत्वसंख्या उत्पद्यते यथा सेनावनादाविति कन्दलीकारः नाम अत्र किञ्चित् बहुत्वं नाम किं बहुत्वम् इति त्रित्वस्यैव अन्यन्नाम वा उत बहुत्वमिति भिन्ना संख्या त्रित्वमिति भिन्ना संख्या वा इति कश्चन नाम द्वित्वादिविषये तु क्लेशः नास्ति त्रित्वम् एवं बहुत्वम् इति श्रूयते खलु तत्र मतभेदः अस्ति कैश्चिदेवम् उच्यते यत् त्रित्वं बहुत्वम् इति तत्र भेदः किमपि नास्ति बहुत्वमपि त्रित्वं भवितुमर्हति इति केचन वदन्ति तथा न त्रित्वम् इति स्पेसिफिक् बहुत्वम् इति जनरल् इति उच्यते मल्टिपल् त्री इति अनयोः मध्ये यथा भेदः त्री इत्युक्तौ स्पेसिफिक् मल्टिपल् इत्युक्तौ तत्र बहवः भवितुमर्हन्ति तत्र संख्यायाः इयत्ता न सम्भवति अतः अत्र कन्दलीकारः नाम न्यायकन्दली इति कश्चन ग्रन्थः तत्कर्तारः एवं वदन्ति यत् यत्र अनियत एकत्वज्ञानं यत्र इयत्ता नैव सम्भवति अनियत एकत्वज्ञानं नाम अयमेकः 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 इति रूपेण यदा गणना नियतरूपेण न सम्भवति किन्तु द्वित्वापेक्षया अधिकं तत् त्रयं वा चतुष्टयं वा इति न ज्ञायते चेत् तत्र बहुत्वम् इति संख्या भवति सा च संख्या त्रित्वसंख्यापेक्षया भिन्ना एव यत्र अनियत एकत्वज्ञानं तत्र त्रित्वादिभिन्ना बहुत्वसंख्या उत्पद्यते यथा सेनावनादौ सेना इत्यस्ति सेना नाम तत्र बहु भवति तत्र सेनायाः इयत्ता संख्या न ज्ञायते सेना वनं नाम वृक्षाणां समूहः वनं कति वृक्षाणां समूहः इत्युक्तौ तत्र किमपि इयत्ता नास्ति तत्र एतावद् वृक्षाणां समूहस्य वनम् इति संज्ञा इत्यपि न वक्तुं शक्यते अतः तद्वत् आचार्यास्तु नाम उदयनाचार्यास्तु त्रित्वादिकमेव बहुत्वं मन्यन्ते ते तु किं वदन्ति तथा न बहुत्वं त्रित्वमिति तथा भिन्नं किमपि नास्ति एकमेव तथा च त्रित्वादिव्यापिका बहुत्वत्वजातिः नातिरिच्यते इति तेषां मतं सेनावनादौ उत्पन्नेपि
तृत्वादौ तृत्वत्वाद्यग्रहः दोषात्। तर्हि यदि सेनावनादौ किमर्थं तृत्वादिग्रहः न सम्भवति, बहुत्वमेव कुतो तत्र ज्ञायते चेत् तत्र तृत्वादिसङ्ख्या दोषवशात् नैव ज्ञायते। तत्र दोषः इति किञ्चित् प्रतिबन्धकं तद्वशात् न ज्ञायते इति ते वदन्ति। इत्थञ्चेतो बहुतरेयं सेनेति प्रतीतिरुपपद्यते, बहुतरा इयं सेना इति प्रतीतिः। तथा च तत्र किमस्ति इत्युक्तौ दोषवशात् तत्र संख्यायाः विशेषः कति संख्याका इयं सेना इति नैव ज्ञायते इति तदपि उपपादयितुं शक्यते। बहुत्वस्य संख्यान्तरत्वे तु तत्तारतम्याभावात् नोपपद्यते इत्यवधेयम्। यदि बहुत्वं यदि तृत्वापेक्षया अन्यदेव चेत् तर्हि तस्यापि पुनः इयत्ता नोक्ता खलु। किं नाम बहुत्वं, तस्य निरूपणं नैव वक्तुं शक्यते इति कृत्वा अयं दोषः अस्ति इत्यतः तृत्वं बहुत्वम् इत्यनयोः अभिन्नमित्येव अभेदः इत्येव अङ्गीक्रियते। यत्र तु केवलं बहुत्वम् एव ज्ञायते इत्युच्यते तत्र तु दोषवशात् इयत्ता विशिष्टा या स्पेसिफिक् नम्बर् इति यदुच्यते तत् नैव ज्ञायते इति एते वदन्ति। तर्हि अनेन संख्यायाः निरूपणं समाप्तं। तर्हि अत्रैव स्थापयामः।